हरिः ओम्। Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Sriman Narayaneeyam Dashakam 41 Shloka 2. निशम्य गोपी वचनात् निशम्य गोपी वचनात् निशम्य गोपी वचनात् उदन्तम् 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 निशम्य गोपी वचनात् उदन्तम् निशम्य गोपी वचनादुदन्तम् निशम्य गोपी वचनादुदन्तम् निशम्य गोपी वचनादुदन्तम्। सर्वे अपि गोपाः सर्वेऽपि गोपाः सर्वेऽपि गोपाः सर्वेऽपि गोपाः भय विस्मय अन्धाः भय विस्मय अन्धाः भय विस्मयान्धाः भय विस्मयान्धाः भय विस्मयान्धाः। निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः। निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः। निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः। त्वत्पातितं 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 घोरपिशाचदेहं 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 त्वत्पातितं घोरपिशाचदेहं त्वत्पातितं घोरपिशाचदेहं त्वत्पातितं घोरपिशाचदेहं। देहुः विदूरे अथ देहुः विदूरे अथ देहुर्विदूरेथ देहुर्विदूरेथ देहुर्विदूरेथ। कुठारकृक्तं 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 देहुर्विदूरेथ कुठारकृक्तं देहुर्विदूरेथ कुठारकृक्तं देहुर्विदूरेथ कुठारकृक्तं। त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेथ कुठारकृक्तं त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेथ कुठारकृक्तं त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेथ कुठारकृक्तं। निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः। त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेथ कुठारकृक्तं। निशम्य गोपवचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः। त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेथ कुठारकृक्तं। निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः। त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेथ कुठारकृक्तं। निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः। त्वत्पातितं घोरपिशाचदेहं। देहुर्विदूरेऽथ कुठारकृत्तम्। निशम्य गोपी वचनादुदन्तम् सर्वेऽपि गोपा भयविस्मयान्धाः। त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुठारकृत्तम्। निशम्य गोपी वचनादुदन्तम् सर्वेऽपि गोपा भयविस्मयान्धाः। त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुठारकृत्तम्।